वृषशैलाधिप एव दैवतन्नः वृषभाद्रेश्वर एव दैवतन्नः फणिशैलाधिप एव दैवतन्नः भगवान् वेङ्कट एव दैवतन्नः श्रीश्रीनिवासः परदैवतन्नः श्रीश्रीनिवासः परमं धनन्नः श्रीश्रीनिवासः कुलदैवतन्नः श्रीश्रीनिवासः परमागतिर्नः भद्राब्जे भाग्यलक्ष्मीः करतलकमले सर्वदा दानलक्ष्मीः दोर्दण्डे वीरलक्ष्मीः हृदयसरसिजे बोधकारुण्यलक्ष्मीः खड्गाग्रे शौर्यलक्ष्मीः निखिलगुणगणाडम्बरे कीर्तिलक्ष्मीः सर्वाङ्गे सौम्यलक्ष्मीः मयितविजयताम् सर्वसाम्राज्यलक्ष्मीः श्रीर्वर्चस्वमायश्चमारोग्यमावेधाच्चोभमानम् महीयते धान्यम् धनम् पदम् बहुपुत्रलाभम् शतसंवत्सरम् दीर्घमायुः श्रियः कान्ताय कल्याणनिधये श्रीवेङ्कटनिवासाय श्रीनिवासाय